ॐ श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिरहृतिवन्तौ ष्टूयमानोऽप्यगुणो विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कृदन्ते कृत्यप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। अस्मिन् नवमे पाठे वयं सर्वादौ तत्र ऋहलोर्ण्यत् इति सूत्रं पठितवन्तः। तत्र क्षन्तव्यः ऋहलोर्ण्यत् इति न यजया च रुच प्रवचर्चश्च इति। एतेभ्यः नाम सूत्रे यजादयः यधातवः परिगणिताः तेभ्यः णे प्रत्ययपरतः कुत्वं न भवति। याज्यं याच्यं रोच्यं प्रवाच्यम् अर्च्यम् इत्यादीनि उदाहरणानि अत्र क्रमशः दृष्टानि। तत उक्तं ऋदुपधत्वेऽपि अत एव ज्ञापकात् ण्यत् इति। एवं खलु कस्य ऋच इति कस्मात् ऋच इति धातोः इति भावः। ततश्च ण्यत् प्रकरणे त्यजेरूपसङ्ख्यानमिति भाष्ये यद्वार्तिकम् उक्तं तद्वार्तिकमादाय त्यजेश्च इति पठितं। त्याज्यम् इति तत्र रूपं साधितं नाम कुत्वं न भवति इति कुत्वा भावे इति भावः। ततः तत्र एवं त्यजि पूज्योश्च इति काशिका तत्र पूजैर्ग्रहणं चिन्त्यम् इत्युक्तं भाष्ये अनुक्तत्वात् ण्यत् प्रकरणे त्यजेरूपसङ्ख्यानम् इति हि भाष्यम् इति तत्र उक्तं। नाम ण्यत् प्रत्ययः पूजधातोः न भवति इत्युक्तम्। अतः तस्य कुत्वनिषेधविषये कथनं कर्तव्यमिति अपि न भवेत् इत्युक्तम्। पूज्यति शब्दस्य तु प्रकारान्तरेण तर्हि तत्र सिद्धिः ज्ञेया। ततः वचो शब्दसंज्ञायाम् इति सूत्रं पठितं। वचधातोः नेति परतः कुत्वाभावः भवति अशब्दसंज्ञायां गम्यमानायां। तत्र उक्तं शब्दाख्यायां तु वाक्यम् इति भवति। वाच्यमिति तु साधितमेव कुत्वरहितं परन्तु वाक्यम् इत्यपि अस्माभिः साधितं। नाम पक्षे भवति नाम तत्र शब्दाख्या यत्र भवति इति भावः। तदनन्तरं प्रयोज्यनियोज्यौ शक्यार्थे सूत्रं पठितं। प्रयोक्तुं शक्यं प्रयोज्यः नियोक्तुं शक्यः नियोज्यः भृत्यः शकिलिङ् चैत्यनेन शक्यार्थे तत्र ण्यत् भवति कृत्यप्रत्ययः इति व्याख्यायां पठितं। ततः भोज्यं भक्षे इति पठितं। भोज्य इति शब्दे ण्यति परतः कुत्वाभावः निपात्यते भक्ष्यार्थे गम्यमाने। भक्ष्यार्थः यदि न भवति तर्हि तु कुत्वं भवति लघुपदगुणोऽपि भवति। लघुपदगुणस्तु भोज्यमित्यत्रापि अस्ति एव। तत्र भोग्यम् अन्यत् इति पठितं। तदनन्तरं ण्यत् प्रकरणे लपिदभिभ्यां चेति वक्तव्यमिति पठितम्। अतः लाप्यं दाभ्यः इति प्रयोगद्वयं साधितं। दभिर्धातुः दभिः इति धातुषु अपठितोऽपि वार्तिकबलात् स्वीकार्यः इति तत्र ग्रन्थकारेण उक्तं। नाम धातुपाठेषु न लभ्यते, वार्तिके लभ्यते, अतः वार्तिके पाठसामर्थ्यात् अयं धातुः ग्राह्यः इत्युक्तं। ततः अग्रे सूत्रं पठितम्। आसुयुवपि रपि लपित्रपिचमश्च लपि इति नास्ति अत्र कौमुद्यां तु आसुयुवपि रपित्रपिचमश्च इत्येव अस्ति। अतः तत्र आमुपसर्गपूर्वकस्य शून्य इति धातोः आसाव्यम् इति रूपं साधितं। युमिश्रणे इति धातुमादाय याव्यं, ततः वाप्यं, ततः राप्यं, ततः त्राप्यं। नाम प्रकृते एतेन सूत्रेण ण्यत् इति प्रत्ययः अत्र विहितः। ततः नाम पौरोदुपधादित्यस्य अयम् अस्माभिः अपवादः दृष्टः। ततः आनाय्यो नित्ये इति पठितं।
आङ् पूर्वात् नयतेः ण्यदादेशश्च निपात्यते दक्षिणाग्निविशेषः एव इदं कः आनाय्य इति यः शब्दः निपात्यते तत्र अयं दक्षिणाग्निविशेषः एव भवति। स हि गार्हपत्यात् आनीयते अनित्यश्च सततम् अप्रज्वलनात् नाम सततं न ज्वलति इति कृत्वा अनित्यः अग्निः आनेयः अन्यः घटादिः इति। तत्र तु नाम अयं निपातनविषयः न भवति। वैश्यकुलाद् आनीतः दक्षिणाग्निश्च तत्र च सततप्रज्वलनं भवति गार्हपत्याग्नौ इति कृत्वा तस्य ततः यः आनीतः सः तु दाक्षिणात्यः सः तु आनेयः इत्येव भवति इति तत्र उक्तं। तदनन्तरं प्रणाय्यो सम्मतौ इति अग्रिमं सूत्रं पठितं। तत्र सम्मतिः प्रीतिविषयभवनं कर्मव्यापारः तथा भोगेषु आदरोऽपि सम्मतिः इत्युक्तं। सम्मति इति विषयस्य एवम् अर्थद्वयम् उक्तम्। असम्मत्यर्थे एव प्रणाय्यशब्दः निपात्यते इति कृत्वा प्रणाय्यश्चोरः इति तत्र उदाहरणं दृष्टं। प्रीत्यनर्ह इत्यर्थः इत्युक्तं। ततः प्रणाय्यः अन्ते वासी इति अग्रे उदाहरणञ्च अस्माभिः दृष्टम्। विरक्तः इत्यर्थः नाम असम्मत्यर्थः एव तत्र भवति इति भावः। असम्मत्या इदं तत्र साध्यते। ततः पाय्यसान्नाय्य निकाय्यधाय्या मानहविर्निवाससामिधेनेषु इति अस्माभिः अग्रिमं सूत्रं पठितं। पाय्यादयः प्रकृते मानादिषु अर्थेषु निपात्यन्ते इति तत्र उक्तं। मीयते अनेन पाय्यं मानम् अत्र मा इति धातुः एव भवति परन्तु एवं तस्य पत्वमपि निपात्यते। तदेव उक्तमेव तत्र ण्यत् धात्वादेः पत्वं च आतो युक् इति युक्। ततः सम्यक् नीयते होमार्थम् अग्निं प्रति इति सान्नाय्यं हविर्विशेषः। हविर्विशेषस्य संज्ञा भवति सान्नाय्यं। ण्यदायादेशः समो दीर्घश्च निपात्यते खलु सान्नाय्यम् इत्यत्र किल। ततः निचीयते अस्मिन् धान्यादिकम् इति निकाय्यो निवासः इति पठितम्। अधिकरणे ण्यत् आय धात्वादेः कुत्वञ्च निपात्यते इत्युक्तम्। धीयते अनया समिति धाय्या ऋक् नाम सामधेनी ऋक् धाय्या भवति इति च अस्माभिः तत्र पठितम्। इति एतावान् भागः अस्माभिः मूलमादाय गते पाठे चर्चितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। आयादेश इति सन्नीया इति स्थिते आयादेशो निपात्यते इत्यन्वयः। निवास इति कुसूलादिरित्यर्थः। अधिकरणे इति चीधातोरधिकरणे ण्यन्निपात्यते इत्यन्वयः। आय इति अचपरकत्वाभावात् आयादेशो अप्राप्तो निपात्यते इत्यन्वयः। धाय्यारिति धाधातोः कर्णे ण्यति आयादेशो निपात्यते इति भावः। सामिधेन्यो नाम समिद आधानार्थ ऋग्विशेषाः। तत्र समिध्यमानो अध्वरे इति ऋचः उपरि प्रक्षेप्य पृथुपादा अमर्त्यः इत्याद्याः ऋक्प्रसिद्धाः इति एतावत् पर्यन्तः च व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे नवमः पाठः अस्य प्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् कृदन्ते कृत्य प्रकरणस्यास्य दशमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र दशमस्य अस्य पाठस्य आरम्भे वयम् अग्रिमं सूत्रं पठामः। सूत्रं वर्तते एवं। कृतौ कुण्डपाय्यसञ्चाय्यौ व्याख्याता इङ्गितं करोति। कृतौ कुण्डपाय्या इति क्रतौ इति सप्तम्यन्तं भवति। कुण्डपाय्यसञ्चाय्यौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। कुण्डपाय्यश्च सञ्चाय्यश्च कुण्डपाय्यसञ्चाय्यौ इति इतरेतरयोगद्वन्द्वः
प्रकृते भवति। तत्र व्याख्यात्रा उच्यते क्रतुविशेषे गम्ये एतौ निपात्येते। क्रतुर्नाम यज्ञः, यज्ञः इति अर्थः भवति। अतः एतादृशे यज्ञार्थे गम्यमाने तत्र कुण्डपाय्य सञ्चाय्य एतौ द्वौ शब्दौ निपात्यते। तत्र अग्रे कथयति कुण्डेनेति, मूले पश्यन्तु, कुण्डेन पीयते अस्मिन् सोमः कुण्डपाय्यः क्रतुः इति कथयति। अत्सरुकैः, अत्सरुकैः चमसैः इत्यर्थः। सरुः, सरुः ज्ञायते खलु, खड्गमुष्टिरिवत् सरुः इत्युच्यते। नाम तादृशी आकृतिः येषु चमसेषु न भवति, तादृशैः चमसैः यस्मिन् यागे सोमः नाम औषधविशेषः, अमृतवल्लर्यादिभिः निर्मितः औषधविशेषः पीयते यस्मिन् यज्ञे, सोऽयं यज्ञः कुण्डपाय्यः यज्ञः भवति इति भावः। एवं खलु, सामान्येन एकवचनं न कुण्डपाय्यः क्रतुः इति एकवचनं सामान्यतया उक्तं वर्तते। अग्रे कथयति यदत्सरुकैश्चमसैर्भक्षयन्ति तदेषां कुण्डम् इति श्रुतिः, श्रुतौ वर्तते इति व्याख्यात्रा तत्र उदाहरणमपि दत्तम्। एवं खलु, तर्हि अत्र किं प्रकृते तदेव कुण्ड उपपदे सति तत्र पाधातोः ण्यत् अपि च युगागमः भवति। कुण्ड पाय्य तद् उपपदसमासः भवति। तत्र कुण्डेन पीयते अस्मिन् इति कुण्डपाय्यः क्रतुः। अतः कुण्डपाय्य, कुण्डपाय्य विभक्तिकार्ये कृते सति कुण्डपाय्य इति शब्दः सिद्धः भवति। सत्रविशेषात्मकः क्रतुः इति तत्र उक्तं। नाम सत्रविशेषात्मकः क्रतुः नाम यज्ञः अत्र गृह्यते इति भावः। सत्रविशेषः भवति यस्मिन्, अथवा सत्रविशेषरूपः एव क्रतुः इति भावः। कुण्डेन इति तृतीयान्ते उपपदे अधिकरणे ण्यत् आतो युक् अस्तु, तदस्माभिः दृष्टमेव। अस्तु, सञ्चाय्य इति अपरः शब्दः प्रकृते वर्तते। सञ्चीयते असौ सञ्चाय्यः इत्युक्तं खलु। व्याख्याता तत्र कथयति सम्पूर्वात् चियः कर्मणि ण्यत् आयादेशस्य निपात्यते इति भावः। एवं खलु, कर्मणि ण्यत् वृद्धिः भवति। सञ्चै आयादेशः, सञ्चाय य सञ्चाय्य, सञ्चाय्यो नाम क्रतुविशेषः क्वचित् शाखायाम् अन्वेषणीयः। नाम अत्र अन्वेषणीयः अयं क्रतुः कः इति। क्वचित् कस्याञ्चित् शाखायाम् अस्य विवेचनं कृतं स्यात् चेत् द्रष्टव्यम् इति भावः, वेदशाखायाम् इति भावः। सम्यक् इति अयं विशेषः एतत् सूत्रगतः भवति। सम्यक्, इदानीम् अग्रिमं सूत्रं वयं पश्यामः। अग्नौ परिचाय्योपचाय्य समूह्याः इत्यस्ति। तत्र अग्नौ इति सप्तम्यन्तं भवति। परिचाय्योपचाय्य समूह्याः इति प्रथमाविभक्तेः बहुवचनान्तं भवति। परिचाय्यश्च उपचाय्यश्च समूह्यश्च परिचाय्योपचाय्य समूह्याः। सम्यक् इति अत्र विग्रहः। तत्र व्याख्याता कथयति अग्नौ गम्ये परिचाय्य उपचाय्य समूह्य एते निपात्यन्ते। नाम अग्न्यर्थे गम्ये। एवं खलु, तत्र कथयति अग्रे अग्निशब्दः इष्टकारचितः स्थण्डिलविशेषे वर्तते। इष्टकारचितस्थण्डिलविशेषे वर्तते। कथयति, क्षन्तव्यः, अहं सम्यक् न पठन् अस्मि। अग्निशब्दः इष्टकाररचितस्थण्डिलविशेषे वर्तते। नाम इष्टकाभिः रचितं यत् स्थण्डिलं, तादृशस्थण्डिलार्थे अग्निशब्दः अत्र वर्तते। इष्टकाभिरग्निं चिनोति इति श्रुतेः। इष्टका कृतचयनेन अग्न्याख्यं स्थण्डिलं निष्पादयति इत्यर्थः। ब्रह्मवादिनो वदन्ति यन्मृदा
चाद्भिः मृदा च अद्भिः च अग्निश्चीयते अथ कस्मादग्निरुच्यते इति यच्छन्दोभिः चिनोति अग्नयो वै छन्दांसि तस्माद् अग्निरुच्यते अथो इयं वा अग्निर्वैश्वानरो यं मृदा चिनोति तस्माद् अग्निरुच्यते इति वाक्यशेषाच्च तदाह अग्निधारणेति। मूले पश्यन्तु, अग्निधारणार्थे स्थलविशेषे एते साधवः। नाम अग्निधारणाया स्थलविशेषे गम्यमाने एते साधवः, एते के परिचाय्य उपचाय्य समूह्य इति एते शब्दाः साधवः नाम निपात्यन्ते इति भावः। एवं खलु, ण्यत् इति प्रत्ययादीनाम् अत्र निपातनं क्रियते इति भावः। कथयति तत्र परिपूर्वात् उपपूर्वाच्च चियः कर्मणि ण्यत् आयादेशश्च निपात्यते। एवं खलु, परिचाय्य उपचाय्य इति भावः। सम्पूर्वस्य वहेस्तु कर्मणि ण्यति सम्प्रसारणं दीर्घश्च निपात्यते। समूह्यं चिन्वीत पशुकामः परिचाय्यं चिन्वीत ग्रामकामः इति तैतरीयश्रुतौ परिचाय्य समूह्यौ प्रसिद्धौ। नाम अग्निधारणार्थे स्थलविशेषौ इति भावः। उपचाय्यस्त्वग्निः क्वचिच्छाखायाम् अन्वेषणीयः। उपचाय्य अग्निः अपि न श्रुतः अथवा न दृष्टः स्यात् व्याख्यात्रा, अतः इत्थमुच्यमानमस्ति। नाम तस्य तु अन्वेषणं कर्तव्यमस्ति इतोपि इति भावः। इति एतत् सूत्रगतः विशेषः अत्र भवति। इदानीम् अग्रिमं सूत्रं वयम् अत्र पठामः। चित्याग्निचित्ये च इत्यस्ति। तत्र चित्यश्च चित्याग्निचित्ये च इत्यस्ति खलु। चित्याग्निचित्ये इति प्रथमाविभक्तेः द्विवचनान्तं भवति। च इति अव्ययपदं भवति। अग्नौ परिचाय्य उपचाय्य समूह्याः इत्यतः तत्र अग्नौ इत्यनुवर्तते। व्याख्याता कथयति चित्यश्च अग्निचित्या च इति द्वन्द्वः। चित्यः इति पुल्लिङ्गे, अग्निचित्या इति स्त्रीलिङ्गे। एवं खलु, चित्यश्च अग्निचित्या च। अस्तु, अग्रे पश्यामः किं कथयति। अग्नौ निपात्येते, नाम एतत् शब्दद्वयम् अग्न्यर्थे निपात्यते इति भावः। अग्रे कथयति चीयते असौ चित्योऽग्निः इति। एवं खलु, कर्मणि ण्यत् तुक् च निपात्यते। चित्यः अग्नि, नाम यः चीयते, यस्य चयनं क्रियते सः अग्निरयं चित्यः भवति। कर्मणि यः तुक् च निपात्यते। अग्रे कथयति अग्नेश्चयनमिति। अग्नेश्चयनम् अग्निचित्या। अग्निशब्द व्याख्याता कथयति अग्निशब्दे षष्ठ्यन्ते भवते चिणो ण्यत् तुक् च तुक् च स्त्रीत्वं लोकात्। स्त्रीत्वं प्रकृते लोकादेव भवति इति भावः। एवं खलु इति अत्र उदाहरणद्वयं ज्ञातव्यम्। अस्मिन् सूत्रे तावानेव विशेषः अस्ति। अग्रे कथयति व्याख्याता प्रैषादिसर्ग इति व्याख्यातमपि स्मार्यते। मूले अस्ति खलु प्रैषादिसर्गप्राप्तकालेषु कृत्याश्च। सूत्रमस्माभिः पठितं वर्तते। लकारार्थप्रकरणे भवन्तः स्मरेयुः। एवं खलु, तत्र प्रैषः विधिः, अतिसर्गः कामचारानुज्ञा इति पठितं। भवता यष्टव्यं भवान् यजताम्, चकारेण लोटोऽनुकर्षणं प्राप्तकालार्थम् इति सर्वं पठितं खलु। एवं खलु, नाम एतेषु अर्थेषु प्रैषादिषु अर्थेषु धातोः कृत्यसंज्ञकाः प्रत्ययाः भवन्ति। चकारात् लोट् च। अतः भवता यष्टव्यं भवान् यजताम् इति विध्यर्थे गम्यमाने कामचारानुज्ञायां च गम्यमानायाम् एवं कृत्याः लोट् च भवति इति अस्माभिः पूर्वं पठितम् अस्ति। अतः सूत्रस्य अवगमने क्लेशो न स्यात्। सम्यक्। न पुनः स्मारणं कृतमस्ति। अस्य च उदाहरणानि यानि उक्तानि सन्ति तेषां च अवगमने अत्रत्यस्य च विचारस्य च अवगमने क्लेशो न स्यात् इति अहं चिन्तयामि।
अग्रे कथयति गम्यमिति मूले किमुक्तं त्वया गन्तव्यं गमनीयं गम्यं गन्तव्यं तत्र प्रैषार्थः अथवा अतिसर्गार्थः भवति एवं खलु। अपि च तत्र किमुक्तं चकारेण लोटः अनुकर्षणं प्राप्तकालार्थम् इति तत्रत्यः सिद्धान्तः अपि अत्र स्मर्तव्यः सम्यक्। त्वया गन्तव्यं गमनीयं गम्यम् इति तु कृत्याः व्याख्याता कथयति गम्यं पूर्वदुपधातिथि ण्यदपवादः क्यपु ननु अग्रे गमनीयं मूले तत्र अनीयर् गम्यम् इत्यत्र यत् गम्यम् इत्यत्र पूर्वदुपधातिथि भावः अस्तु पूर्वदुपधाति ण्यदपवादः क्यप् ऋदुपदः च क्लुपिच्छ्रुतेः पूर्वदुपधात् इति ण्यदपवादः गम्यम् इत्यत्र कः सः अत्र दोषः पूर्वदुपधात् इत्यनेन क्यप् न खलु विधीयते तत्र यदेव विधीयते पूर्वदुपधात् इति ण्यदपवादः यत् इति भावः सम्यक् अतः क्यप् तत्र तत् किञ्चित् परिष्करणीयं तत् यद्यपि मध्ये रेखा अपि स्थापिता वर्तते तत्र यत् इति स्थापनीयम् अस्तु। अग्रे कथयति ननु सामान्येन भावकर्मणोः विहितानां कृत्यानां प्रैषादिषु तदभावे च सिद्धेः प्रैषादिषु कृत्यविधिर्व्यर्थः इत्यतः लोटा बाधा इति लोटा बाधा इह लोटा बाधा मा भूत् इति पुनः कृत्यविधिः स्त्र्यधिकारात् ऊर्ध्वं वा स्वरूपविधिः क्वचिन्न इति ज्ञापयति एवं खलु। अत्र अवतरणिकाया उक्ता व्याख्या तत् सम्यक् अवगन्तव्या किमुक्तं ननु सामान्येन भावकर्मणोः विहितानां कृत्यानां प्रैषादिषु तदभावे च सिद्धेन प्रैषादिषु अर्थेषु अपि ते भवन्त्येव अभावे वाचते भवन्त्येव प्रैषादिषु कृत्यविधिर्व्यर्थः नाम प्रैषादिषु कृत्यविधिः कुतः इत्यतः लोटा बाधा मा भूत् कथयति इह प्रैषादिषु कृत्यविध्यभावे लोट् चेत् प्रैषादिषु लोटा विशेषविहितत्वेन कृत्यानां बाधः स्यात् कृत्यानां प्रैषाद्यभावे भावकर्मणोश्चरितार्थत्वात् अतः प्रैषादिषु कृत्यानां लोटा बाधनिवृत्तये पुनः कृत्यविधिरित्यर्थः नाम पुनः अत्र कृत्यविधिः क्रियते कृत्यविधिः अत्र भवत्येव इति भावः इति उच्यते। अग्रे पुनः अत्र कश्चन पक्षः उपस्थाप्यते कोऽयं पक्षः इति चेत् प्रकृते कथयति ननु वासरूपविधिनैव लोटा प्रैषादिषु कृत्यानां बाधो न भविष्यति इत्यत आह स्त्र्यधिकाराद् ऊर्ध्वम् इति एवं खलु वासरूपविधिना एव लोटा प्रैषादिषु कृत्यानां बाधः न भविष्यति एवं वासरूपविधिः प्रवर्तते खलु एवं खलु इत्यत आह किमाह इति स्त्र्यधिकारात् ऊर्ध्वम् इति मूले उक्तं खलु स्त्र्यधिकारात् ऊर्ध्वं वा स्वरूपविधिः क्वचिन्न इति ज्ञापयति कथयति स्त्रियाङ्क्तिन् इत्यतः ऊर्ध्वम् इत्यर्थः प्राक् स्त्रियाः वा स्वरूपविधिः इति भाष्यम् अग्रे कथयति व्याख्याता ननु स्त्र्यधिकारात् ऊर्ध्वं वा स्वरूपविधेः अप्रवृत्तौ स्त्रियाङ्क्तिन् इति सामान्यविहितस्य तिनः षिद्विधादिभ्योङ् इति विशेषविहितस्य नित्यवादः स्यात् ततः क्षमाक्षान्तिः विधाभित्तिः इत्यादि न स्यात् इत्यतः क्वचिन्नेति मूले उक्तं खलु क्वचिन्न ज्ञापयति क्वचिदित्यस्य अनिर्धारणादाः तेन मूले व्याख्याता कथयति तेन कृत्य ल्युट् तुमुन् खलर्थेषु नेति भावः नेति मूले उक्तं खलु तेन कृत्य ल्युट् तुमुन् खलर्थेषु न इति सिद्धम् एवं खलु नाम येषु विधिषु तत्र वासरूपविधिः तत्र न भवति इति भावः इति सिद्धं कथयति येषु वासरूपविधिर्नास्ति इत्यर्थः नाम येषु वासरूपविधेः प्रवृत्तिः न भवति एवं खलु क्त ल्युट् तुमुन् खलर्थेषु इत्युक्तम् एवं खलु
अग्रे कथयति पुनः स्त्र्यधिकारात् प्राग् वासरूपविधिः न तु तत ऊर्ध्वम् इति भाष्यस्य तल्युट् तुमुन खलर्थेषु वासरूपविधिर्नास्ति इत्यत्र सङ्कोचः इति भावः। एवं खलु अत्र व्याख्यानम् एव शरणं न व्याख्यानं प्रयोगशरणं भवति प्रयोगं पुरस्कृत्य व्याख्यानं क्रियते इति भावः। सम्यक् अतः इदमग्रेपि ज्ञातव्यम् अस्माभिः वा न वा? नाम तत्र यः पक्षः उपस्थापितः नाम ननु सामान्येन भावकर्मणोः विहितानां कृत्यानां प्रैषादिषु तदभावे च सिद्धेः प्रैषादिषु कृत्यविधिर्व्यर्थः इत्यतः आह किं लोटाबाधः मा भूत् इति पुनः कृत्यविधिः स्त्र्यधिका लोटाबाधः न मा भूत् इति पुनः यः कृत्यविधिः यत्र कृतः सः ज्ञापयति यत् स्त्र्यधिकारात् ऊर्ध्वं वा स्वरूपस्थितिः क्वचिन् न इति ज्ञातम्। तेन क्ता ल्युट् तुमुन् खलर्थेषु न इति सिद्धं नाम वा स्वरूपविधिर्न भवति इति सिद्धं भवति इति भावः। इतरत्र तु भवति इति भावः। अत एव तत्र उक्तं खलु क्षमाक्षान्तिः भिदाभित्तिः इत्यादयः प्रयोगाः सिद्ध्यन्ति इति तत्र दृढम् अस्माभिः मनसि इदं स्थापनीयं भवेत् इति। यद्यपि इदं सूत्रम् अस्माभिः पूर्वं पठितमासीत् भवन्तश्च स्मरेयुः परन्तु तत्सूत्रध्वनितः विशिष्टः सिद्धान्तः तु अस्माभिः अत्रैव अधुना पठितः इति कश्चन विशेषः। अत्र अग्रे कथयति व्याख्याता अर्हे कृत्यत्रिचश्च इति। इदमपि सूत्रम् अस्माभिः पूर्वं पठितमासीत् तदेव कथयन् अस्ति व्याख्याता प्राग्व्याख्यातेति विशेषविवक्षया स्मार्यते प्राग्व्याख्यातम् इति वक्तव्यमस्ति। प्राग्व्याख्यातम् इति विशेषविवक्षया अत्र स्मार्यते इति भावः। एवं खलु तत्र स्तोतुमर्हः स्तुत्यः स्तुतिकर्म एवं खलु। ततः अपि पूर्वं व्याख्याता किं कथयन् अस्ति इति पश्यामः। लिङ् यदि इत्यतः लिङ् अनुकर्षणार्थश्चकार इत्युक्तं प्राक् नाम इदं पूर्वमुक्तम्। अग्रे ननु अर्हे अनर्हे च सामान्यविधानादेव अर्हे अपि कृत्यतृचोः सिद्धयोः पुनस्तद्विधिर्व्यर्थः इति इत्यतः आह। पुनः पठनीयः अयं पक्षः किं नाम एषा अवतरणिका कथयति सूत्रमस्ति अर्हे कृत्यतृचश्च कथयति ननु अर्हे अनर्हे च सामान्यविधानादेव अर्हे अपि कृत्यतृचोः सिद्धयोः पुनस्तद्विधिर्व्यर्थः इत्यतः आह लिङाबाधेति मूले उक्तं खलु लिङाबाधः मा भूत् इति कृत्यतृचोर्विधिः। ततः पूर्वं मूले उक्तवान् खलु किं स्तोतुमर्हः स्तुत्यः स्तुतिकर्म। स्तुत्यः इत्येतस्य अर्थः तत्र स्तुतिकर्म इति भवति। स्तोतुमर्हः स्तुत्यः स्तुतिकर्मविशेषः इति भावः। स्तोता स्तुतिकर्ता एवं खलु त्रिच् अर्हे कृत्य त्रिचश्च इत्युक्तं खलु त्रिजन्तस्य इदमुदाहरणं स्तोता अर्थात् स्तुतिकर्ता नाम स्तुतिं कर्तुं योग्यः अर्हः इति भावः। लिङामाभूत् इति कृत्यत्रिचोर्विधिः इति व्याख्याता कथयति अर्हे च इत्येतावती एव उक्ते चकारानुकृष्टस्य लिङः एव अर्हे विधिः स्यात्। चकारानुकृष्टस्य लिङः एव अर्हे विधिः स्यात् तथा च अर्हे कृत्यतृचोः विधिर्न स्यात्। अर्हे विशेषविहितेन लिङाबाधात् अनर्हे कृत्यतृचोः चरितार्थत्वात्। एवं खलु वासरूपविधिस्तु स्त्र्यधिकारादूर्ध्वं न प्रवर्तते इत्युक्तम् अतो लिङाबाधः मा भूत् इति कृत्यतृचोर्विधिरित्यर्थः। एवं खलु नाम
वासृविधिः स्त्र्यधिकारादूर्ध्वं प्रवर्तते इत्येतदर्थं प्रकृते कृत्यतृचोः ग्रहणम् इति नास्ति। तत्तु पूर्वसूत्रेणैव अस्माभिः ज्ञातं वर्तते। प्रैषादिसर्वप्राप्तकार्येषु इत्यत्रैव सः सिद्धान्तः ज्ञापितः वर्तते। वा न वा? तत्रैव उक्तं खलु, नाम इह लोटाबाधः मा भूत् इति पुनः कृत्यविधिः स्त्र्यधिकारादूर्ध्वं वासृविधिः क्वचिन्न इति ज्ञापयति। तत्तु पूर्वमेव ज्ञातं वर्तते। अतः प्रकृते तु किमर्थं कृत्यतृचोः ग्रहणं न लिङा बाधा मा भूत् खलु, नाम लिङा एव तत्र कृत्यप्रत्ययानां त्रिचः च बाधः स्यात्। यदि अर्हे च इत्येव सूत्रं तत्र क्रियेत, अतः कृत्याः अपि भवेयुः, त्रिज अपि भवेत् इत्येतदर्थं कृत्यतृचोः विधिः अत्र कृतः वर्तते इति भावः। समीचीनम्। इति अयं विशेषः एतत् सूत्रगतः भवति। इदानीं वयं अत्र बहु विस्तरेण वक्तव्यमिति किमपि नास्ति, यतः वयं प्रैषादिसर्ग इत्यादि सूत्रं पूर्वं विस्तरेण पठितवन्तः स्मः। अतः प्रकृतसिद्धान्तः अस्माभिः नूनमेव विस्तरेण अवगन्तुं शक्यते, क्लेशो न स्यात् इति चिन्तयामः। अस्तु, अग्रे भव्यगेया इति व्याख्याता इङ्गितं करोति। अग्रे मूले पश्यामश्चेत् तत्र सूत्रं भवति भव्यगेयप्रवचनीयोपस्थानीयजन्याप्लाव्यापात्या वा इत्यस्ति। अत्र भव्यगेयप्रवचनीयोपस्थानीयजन्याप्लाव्यापात्याः इति प्रथमाविभक्तेः बहुवचनान्तमिदं पदं भवति। वा इति च पदान्तरं भवति अव्ययम्। सम्यक् इत्यस्ति। तत्र भव्यश्च गेयश्च प्रवचनीयश्च उपस्थानीयश्च जन्यश्च आप्लाव्यश्च आपात्यश्च एतेषाम् इतरेतरयोगद्वन्द्वः भवति। एवं खलु? आम्, तृतीयाध्यायस्य चतुर्थपादस्य इदं सूत्रं वर्तते। सत्यम्। इतः पूर्वं तु वयं प्रथमे पादे स्मः, चित्याग्निचित्ते च इत्यादिषु। एवं खलु? ततः पुनः प्रैषादिसर्ग इति अस्माभिः तृतीयाध्यायः प्रविष्टः। एवं खलु? प्रैषादिसर्ग प्राप्तकार्यकृत्या तृतीयाध्यायस्य सूत्रं वर्तते खलु? ततः अर्हे कृत्य तृतीयाध्यायस्य तृतीयपादे एव अर्हे कृत्यतृचश्च लिङ्ग्यत् इत्यादिकं सर्वं तत्रैव अस्ति। भवतु। आम्, भव्यगेय इति तु सत्यं चतुर्थे पादे वर्तते। सम्यक्। अतः तत्र किं किम् अनुवर्तते इति सर्वं द्रष्टव्यं। तत्र सूत्रक्रमः तद् कर्तरी कृत् इत्यादिकम् अस्ति। अतः एव तत्र अग्रे कथयन् अस्ति व्याख्याता कर्तरिवेति। मूले उच्यते खलु किम्, एते कृत्यान्ताः कर्तरि वा निपात्यन्ते। एवं खलु? अतः वयं तु भावकर्मणोः प्रपञ्चने आस्म एतावता अनुक्षणं कर्तृर्थः कुतः आयातः प्रकृते इति चेत् तथा न शङ्कनीयं। वयम् इदानीं पादान्तरं प्रविष्टाः स्मः, नाम चतुर्थे पादे स्मः। तत्र च कर्तरि कृत् इति अस्ति। ततः कर्तरि इति अर्थः अनुवर्तते। व्याख्याता कथयन्नेव अस्ति, कर्तृकृत् इत्यतः अनुवृत्तं वेत्यनेन सम्बध्यते। तथा च कर्तरि वा एते निपात्यन्ते, अन्यत्र नेति फलति। एवं खलु? नाम कर्तरि विकल्पेन एते निपात्यन्ते। वा इत्यपि अस्ति खलु? अन्यत्र नाम कर्तृभिन्नार्थे कथयति अत्र अन्यत्र इत्यस्य अनिर्धारणादाः पक्षे इति मूले उक्तवान् खलु, एते कृत्यान्ताः कर्तरि वा निपात्यन्ते पक्षे तयोरेव इति सकर्मकात् कर्मणि। एवं खलु? अकर्मकात् तु भावे ज्ञेयाः इत्यस्ति। व्याख्याता कथयति अन्यत्रापि न सर्वत्र किन्तु तयोरेव कृत्यक्तखलर्थाः इति सूत्रेण सकर्मकात् कर्मणि अकर्मकात् भावे एते कृत्याः ज्ञेयाः इत्यर्थः। सम्यक्।
तयोरेव कृत्यक्तखलर्थाः इति सूत्रे लः कर्मणि इत्यस्मात् सकर्मकेभ्यः कर्मणि अकर्मकेभ्यः भावे इत्यनुवर्तते इति भावः। तत्तु पूर्वमपि अस्माभिः विषयः स्फुटीकृतः वर्तते। सम्यक्। इदानीम् अग्रे भवति इति भव्यः। भव्य इत्यत्र कथयति, तत्र व्याख्याता कथयति कर्तरि अचोयत्। भव्य इत्यत्र भूधातोः कर्तृर्थे अजन्तत्वात् यत् प्रत्ययः प्रकृते निपात्यते इति भावः। कर्तृर्थे विशेषः एषः कर्तृर्थे। सम्यक्। तत्र अग्रे कथयति, पक्षे तयोरेव सकर्मकात् कर्मणि, एवं खलु, अकर्मकात् तु भावे ज्ञेयाः भवति इति भव्यः इति। तद् इदं तु पठितमेव खलु। भवति इति भव्यति कर्तरि, भव्यम् अनेन वा इति द्रष्टव्यमस्ति वस्तुतः। भव्यम् अनेन वा कथयति भावे यत्, अत्र भावे यत् प्रत्ययः वर्तते। अग्रे गेय इति शब्दः अस्ति खलु, तद्विषये कथयति, गायति इति गेयः। कर्तरि यत् प्रत्ययः प्रकृते वर्तते। व्याख्याता कथयति, गाधातोः कर्तरि यत् ईद्यति इति प्रकृतेः ईत्वं। कर्तरि यत् केन, अचो यत् इत्यनेनैव, यतः अजन्तः खलु धातुः, गुणः, एवं खलु। ततः अग्रे कथयति, साम्नां कर्मणाम् अनभिहितत्वात् कृद्योगे षष्ठी, एवं खलु। कर्तुः अभिहितत्वात् प्रथमा, एवं खलु। नाम गायति इति गेयः साम्नाम् अयं साम्नां गेयः इति। तर्हि प्रकृते साम्नाम् इति तत्र कृद्योगे षष्ठी भवति। साम्नां कर्मणाम् अभिहितत्वात् कृद्योगे षष्ठी कर्मणाम् अनभिहितत्वात् कृद्योगे षष्ठी भवति। कर्तृकर्मणोः किं तद्, तत्र कृति, कर्तृकर्मणोः कृति इति खलु वयं पठामः। तत् नाम यः गानं करोति सः गेयः, कर्तरि प्रकृते वर्तते अयं यत् प्रत्ययः, एवं खलु। गै शब्दे इत्यस्मात् सिद्धिः भवति इति उक्तमेव खलु। गेयं साम अनेन इति मूले उक्तं खलु। गेयं साम अनेन वा इत्यादि कथयति। कर्मणि यत् सकर्मकत्वात्, अत्र कर्मणि यत् वर्तते, न तु भावे। कर्तुः अनभिहितत्वात् तृतीया, कृद्योगे षष्ठी तु कृत्ययोगे कर्तरि वैकल्पिकी, कृत्यानां कर्तरि वा इत्युक्तेः। तत्पूर्वं पठितमस्ति खलु अस्माभिः कारकप्रकरणे। इत्यादीति अन्यानि उदाहरणानि अपि अत्र ज्ञेयानि। प्रवचनीयः गुरुः वेदस्य, प्रवक्ता इत्यर्थः। कर्तरि अनीयर्, प्रवचनीयो वेदः गुरुणा वा, अत्र कर्मणि अनीयर्। सम्यक्। अग्रे किमस्ति, उपस्थानीय इति अस्ति खलु। तत्र व्याख्याता कथयति, उपस्थानीयः शिष्यो गुरोः, शिष्यः गुरोः उपस्थानीयः, एवं खलु। इति तत्र कर्तरिप्रयोगः। उपस्थानीयो गुरुः शिष्येण वा इति कर्मणि प्रयोगः, एवं खलु। अग्रे कः अस्ति प्रयोगः, जन्यशब्दः अस्ति सूत्रे। जन्यः असौ कर्तरिप्रयोगः, जन् धातोः यत् अत्र कर्तरि अस्ति। जायते इत्यर्थः। जन्यम् अनेन इति वा इति तु भावप्रयोगः, एवं खलु। अपि च उपस्थानीयः गुरुः, आं सत्यं, पूर्वं तत् कर्तरिकर्मणि एव। जन्यम् अनेन इति भावप्रयोगः। अग्रे आप्लावते असौ, आप्लाव्यः,
इति कर्तरिप्रयोगः ओरावश्यक इति कर्तरि इणत् आप्लाव्यम् अनेन वा इति च भावे प्रकृते इणत् इति चिन्तयामि। अग्रे कथयति आपतत्यसौ आपात्यः आपात्यशब्दः अस्ति खलु अन्ते अन्तिमः इति कर्तरि प्रकृते ण्यत् प्रत्ययः तदेव कथयति ऋहलोर्णत् इति कर्तरि णत् आपात्यम् अनेन वा इति भावे। अग्रे कथयति शकिलिङ् च कथयति इत्यपि व्याख्यातं प्राक् विशेषविवक्षया सूत्रक्रमात् इहोपन्यस्तं नाम पूर्वं व्याख्यातं वर्तते विशिष्टया विवक्षया पुनः अत्र अस्य उपन्यासः कृतः। कथयति नन्विह चकारानुकृष्टकृत्यविधिर्व्यर्थः क्व शकिलिङ् च चकारद्वारा कृत्यविधिः अत्र स्वीक्रियते खलु सः व्यर्थः कुतः शक्तौ अशक्तौ च भावकर्मणोः सामान्यतः कृत्यविधितः एव शक्तावपि सिद्धेः एवं खलु इत्यतः लिङ्गाबाधेति मूले उक्तं खलु आदौ उदाहरणानि दत्तानि वोढुं शक्यः वोढव्यः वहनीयः वाह्यः एवं खलु अत्र कृत्याः अपि भवन्ति शक्तौ इति भावः वोढुं शक्यः इत्येतस्मिन् अर्थे वोढव्यः वहनीयः बाह्यः इत्यादयः प्रयोगाः भवन्ति इति भावः। पूर्वं तु वहेत् इति लिङ् पठितमासीत्। व्याख्यात्रा किमुक्तं लिङ्गाबाधः इति कथयति लिङ्गाबाधः मा भूत् इति कृत्योक्तिः एवं खलु शकिलिङ् इत्येतावता एव उक्ते शक्तौ विशेषविहितेन लिङ्गा कृत्यानां बाधः स्यात् अशक्तौ कृत्यानां चरितार्थत्वात् वासुरूपविधिस्तु स्त्र्यधिकारात् ऊर्ध्वं न इत्युक्तमेव इति भावः नाम तदर्थमिदं न तत्तु पूर्वं प्रैषातिसर्ग इत्यत्र प्रतिपादितम् अस्ति एवं खलु। लाघवादिति मूले कथयति लाघवाद् अनेनैव ज्ञापनसम्भवे प्रैषादिसूत्रे कृत्याश्च इति सुत्यजम् एवं खलु अर्हे कृत्य त्रिचोर्ग्रहणञ्च कोऽर्थः नाम इह चकारमात्रेण वासरूपविधेः स्त्र्यधिकाराद् ऊर्ध्वम् अनित्यताज्ञापनं सम्भवति अतः प्रैषादिसर्ग इति सूत्रे कृत्यग्रहणेन अर्हे कृत्यत्रिचश्च इत्यत्र कृत्यत्रिजग्रहणेन च तज्ज्ञापनाश्रयणे गौरवम् इति भावः एवं खलु इत्यादिसूत्रे कृत्याश्च इति सूत्रे सुत्यजं नाम त्यक्तुं शक्यते किं कृत्यग्रहणमिति भावः प्रैषादिसर्गप्राप्तकालेषु कृत्याश्च कृत्यग्रहणं खलु तत्र क्रियते किञ्च कृत्याश्च इति तत्र नैव तत्रैव इदमुच्यमानमस्ति लाघवाद अनेनैव ज्ञापनसम्भवे प्रैषादिसूर्गे सूत्रे कृत्याश्च इति सुत्यजम् अपि च अर्हे कृत्यत्रिचोश्च इत्यत्र कृत्यग्रहणं च न कर्तव्यम् इति नाम प्रकृतेव च ग्रहणसामर्थ्यात् तत्र वासरूपविधेः स्त्रियाङ्क्तिनि इति स्त्रियाम् इति स्त्र्यधिकारात् ऊर्ध्वम् अनित्यता ज्ञापनं सम्भवति इति भावः सम्यक् इति विशेषाः केचन अत्र सन्ति। अग्रे कथयति इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमाख्यायां कृत्यप्रकरणं समाप्तम् समीचीनं। मूले च कथयति इति कृत्यप्रकरणम् इति अत्र कृत्यप्रपञ्चनं समाप्तं भवति। अत्र अपवादाः दृष्टाः सर्वत्र पाणिनीय उत्सर्गापवादव्यवस्था भवत्येव वयं जानीमः। अग्रिमं प्रकरणमादाय वयम् अग्रे उपस्थिताः भविष्यामः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कृदन्ते कृत्यप्रकरणस्यास्य दशमः अन्तिमश्च एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।